श्रीगणेशाय नमः कैलाशपर्वतेरं मे शम्भुं चन्द्रार्धशेखरं षडाम्नायसमायुक्तं प्रपचनगकन्यका पार्वती उवाच देवश परमेशान् सर्वशास्त्रार्थपारय उपायमृणवनाशस्य कृपया वद साम्प्रतम् श्रीशिव उवाच सम्यक्कृष्टं त्वया भद्रे लोकानां हि काम्यया तत्सर्वं स सावधानावधारय अस्य श्रीऋणहरणकर्तु गणपतिस्तोत्रमन्त्रस्य सदाशिव ऋषिः अनुस्तुपच्छन्दः श्रीऋणहरणकर्तु गणपतिर्देवता ग्लौम्बीजं गः शक्तिः मम सकलऋणनाशने जपे विनियोगः ऋषयादिन्यासः ॐ सदाशिव ऋषये नमः शिरसि ॐ अनुस्तुप्छन्दसे नमः मुखे श्रीऋणहर्तुगणेशदेवतायै नमः हृदि ॐ ग्लौं न मा गुह्ये ॐ गः शक्तये नमः पादयोः ॐ गोमकीलकाय नमः सर्वाङ्गेषु अथ करन्या सह ॐ गणेश अङ्गुष्ठाभ्यां नमः ॐ ऋणं छिन्धी नमः ॐ वरेण्यम् मध्यमाभ्यां नमः ॐ अनामिकाभ्यां नमः ॐ नमः कनिष्ठिकाभ्यां नमः ॐ फट करतलकरपृष्टाभ्यां नमः अथ हृदयादिन्यासः ॐ गणेश हृदयाय नमः ॐ ॐणम् छिन्दी शिरसे स्वाहा ॐ वरेण्यम् शिखायैव ॐ हुं कवचाय हुं ॐ नमः नेत्रत्रयाय वौषट ॐ फट अस्त्राय फट सिन्दूरवर्णम् द्विजम् गणेशम् लम्बोदरम् पद्मदले निविष्टम् ब्रह्मादिदेवी परिसेव्यमानम् सिद्धैर्युतं तम् प्रणमामि देवम् अकस्तोऽत्र मन्त्रपाठः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पुत्र ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पुत्र ऋणनाशं करोतु मे हिरण्यकश्यपादीना वदार्थे विष्णुनार्चितः सदैव पुत्र ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथप्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्र ऋणनाशं करोतु मे भास्करेण गणेशस्तु पूजितच्छवसिद्धये सदैव पुत्र ऋणनाशं करोतु मे शशिनाकान्तिसिद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रं ऋणनाशं करोतु मे पालनाय च तपसा विश्वामित्रेण पूजितः सदैव पुत्र ऋणनाशं करोतु मे इदम् तृणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारम् पठेन्नित्यम् वर्षमेकम् समाहितः दारिद्र्यम् दारुणम् त्यक्त्वा कुबेरसमताम् व्रजेत् भणन्तोऽयम् महामन्त्र सार्धपञ्चदशाक्षरः श्रीगणेशम् ऋणम् छिन्दि वरेण्यं हुम् नमः फट इमम् अत्र पडेदन्ते ततश्चावर्तयेच्छुभिः एकविंशतिसङ्ख्याभिः पुरश्चरणमीरितं सहस्रवर्तनात् सम्यक् प्रियतां प्रीयतां व्रजेत् बृहस्पतिसमो ज्ञानं न्यधने धनपतिर्भवेत् अस्य वयुतसङ्ख्याभिः पुरश्चरणमीरितम् लक्ष्मावर्तनात् सम्यक् वाञ्छितं फलवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः श्रीकृष्णयामलतन्त्रागत उमामहेश्वरसंवादे श्री उमा श्रीऋणहर्ता गणेशस्तोत्रम्